चंद्रमा षड्भुता सर्वं कल्पयति समेधातु प्रजां पशून् पुष्टियशः ऋतवश्चरे कल्पन्ताम् अन्नहुं सप्तहोता सप्राणस्य प्राणः समेधातु प्रजां पशून् पुष्टियशः प्राणस्य चरे प्राणभूयात् द्यौरष्टहोता सोनाधिष्यः समेधातु प्रजां पशून् पुष्टियशः आधिष्यश्च भूयासम् आदित्यो नवहोता स तेजस्वी समेधातु प्रजां पशून् पुष्टियशः तेजस्वी च भूयासम् प्रजापतिर्दशहोता स हिदगुं सर्वम् समेधातु प्रजां पशून् पुष्टियशः सर्वं च मे भूयात् शरमानं भवति शरायुः पुरुषः शतेन्द्रियः आयुष्येन्द्रिये प्रतिष्ठति हरिः ॐ Thank you.
Oh.